ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ श्री परमात्मने नमः। अथ श्री विष्णुसहस्रनामस्तोत्रम्। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकारूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायनोवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषतः। युधिष्ठिर उवाच किमेकं दैवतं लोके किमुवापेकं परायणं तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवा शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपनमुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव सार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यस्य यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवं। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं तवैरर्चिन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् स प्रलयं यन्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत् प्रभो भूतकृद् भूतभृद्भावो भूतात्मा भूतभावना भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोचर एव च। योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंहवपु श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्या पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभु विश्वकर्मा मनुस्त्वष्टाथवेष्टस्थभिरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्ष प्रतर्धनः प्रभुतः स्त्रीककुबधाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठ प्रजापति
हिरण्यगर्भो भूगर्भो माधवो मधुसूदन ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रम अनुत्तमो दुराधर्षा कृतज्ञ कृतिरात्मवान् सुरेशा शरणं शर्मा विश्वरेता प्रजाभव अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शन अज सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषा कपिरमे आत्मा सर्वयोगविनिश्रितः वसुर्वसुमना सत्यः समात्मा संहितः समः अमोघा पुण्डरीकाक्षो वृषकर्मा वृषाकृति रुद्रो बहुशिरा बभ्रुर्विश्वयोनि शुचिस्रवः अमृतः शाश्वतः स्थाणुरिबर्हारोः महातपः सर्वगः सर्वविधिभानुरिविश्वक्सेनो जनार्दन वेदो वेदविदं व्यङ्गो वेदाङ्गो वेदविति कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहा चतुर्द्रष्ट चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसु उपेन्द्रो वामनः प्रांशुरमोघः शुचिरुर्जितः अतीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् मे आत्मा महादृदृक् महेश्वासो महीभरिता श्रीनिवास सतां गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंस सुपर्णो भुजगोत्तमः हिरण्यनाभसुतपा पद्मनाभ प्रजापतिः अमृत्यु सर्वदृक्सिंह सन्दाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्रवि वाचस्पतिरुदारधि आग्रणिर्ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपादे आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दन संवर्तको वनिहिरनीलो धरणीधर सुप्रसाद प्रसन्नात्मा विश्वधृ विश्वभुग विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृत्सुचि सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधन वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदर वरधनो वर्धमानः विविक्त श्रुतिसागर सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसु नैकरूपो बृहद्रूपः शिपिविष्टा प्रकाशन ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः रिद्धस्पष्टाक्षरो मन्त्रः चन्द्रां सुरभास्कर द्युतिः अमृतां सुध्ववो भानुः ससबिन्दु सुरेश्वरः औषधं जगतः सेतुः सत्यधर्म पराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृतकान्तः कामकामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महासन अदृश्यो व्यक्तरूपः सहस्रजितनन्तजिते इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुषो वृषा क्रोधः क्रोधकृतिकर्ता विश्वबाहुर्महीधर अच्युता प्रथिता प्राण प्राणदो वासवानुज अपां निधिरधिष्ठानमप्रमत्ता प्रतिष्ठितः कंदधरो धुर्यो वरदो वायुवाहन
वासुदेवो बृहद्भानुः रादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरशौरिर्जनेश्वरः अनुकूलसतावरतः पद्मिपद्मनिवेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भः शरीरभृदे महर्षिरिद्धवृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरि सर्वलक्षणलक्षणीयो लक्ष्मीवान् समितिञ्जयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमितासनः उद्भवक्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुव परहृदि परमस्पष्ट तुष्टपुष्टः सुवेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुष प्राणदः प्रणव पृथु हिरण्यगर्भशत्रुनो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधन अनिर्भिन्नथविष्टो भूरिधर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमा समीहन यज्ञयुज्यो महेजश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्म सुघोषः सुखदा सुहृदे मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापना सुवसो व्यापी नैकात्मा नैककर्मकृते वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृत् धर्मी सदसाक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गवस्तिनेमि सत्त्वस्था सिंहो भूतमहेश्वर आदिदेवो महादेवो देवेशो देवभृतिगुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीराभूतभृतभोक्तः कपीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमः पुरुजितपुरुषोत्तमः विनयो जय सत्यसन्धो दासार्ह सात्वताम्पति जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः आम्बो निधिरनन्तात्मा महोदधिसयुन्तकः अजो महारस्वाभाव्यो जितामित्रप्रमोदन आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपति त्रिपदस्त्रिदशादक्षो महाशृङ्गकृतान्तकृते महावराहो गोविन्द सुसेन कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधर वेदासाङ्गजितः कृष्णो दृढशङ्करसणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महावनः भगवान् भगः नन्दी वनमाली हलायुध आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुरिदारुणो द्रविणप्रद दिवि स्त्री सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिशामा सामगः साम निर्वाणं भेषजं विसगे संन्यासकृच्छमा शान्तो निष्ठा शान्तिपरायणम् शुभांग शांतिदा स्रष्टा कुमुद कुबलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रिया अनिवरति निवृत्तात्मा संक्षेप्ता क्षेमकृत् शिवः
श्रीवत्सवक्षा श्रीवासा श्रीपति श्रीमताम्बरः श्रीधश्रीश श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधर श्रीकरः श्रेया श्रीमान् लोकत्रयाश्रयः सोक्षसङ्गसतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्ति छिन्न संशयः उदीर्ण सर्वतः चक्षुरनीशा शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकाशोकनाशनः अर्चिस्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामिकान्तः कृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्म ब्रह्मा विवर्धन ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रिया महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहवि ताभ्यस्तव प्रियस्तोत्रं स्तुतितोतारणप्रियः पूर्णपूरयिता पुण्या पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठा सन्निवाससु यामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकामूर्तिरव्यक्ता शतमूर्ति शताननः एकोनैकः सवः किं यत्तत् पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्ग चन्दनाङ्गदी वीरः विषमशून्यो धृता शिरसलसलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृगे सुमेधा मेधजो धन्य सत्यमेधाधराधर तेजो वृषो द्युतिधरः सर्वशास्त्रावृताम्बरः प्राग्रहो निग्रहो व्याघ्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गति चतुरात्मा चतुर्भाव चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः सुतन्तु स्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुराक्षोभ्यः सर्वभागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः परजन्य पावनो नीलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजित् शत्रुतापनः न्यग्रोधोदुम्बरः स्वत्थः साढुरान्ध्रनिषूदनः सहर्षासिः सप्तजिह्वा सप्तैधा सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहद्कृशस्थूलो गुणभिन्निर्गुणो महान् आधृता स्वधृता स्वस्य प्राग्वंशो वंशवर्धनः भारभृतिकथितो योगी योगी सः सर्वकामदः आश्रमाश्रमणक्षामा सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजित सर्वसहो नियन्ता नियमो यमः
सत्त्वान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियार्होः प्रियकृतप्रीतिवर्धनः विहाय सगतिर्ज्योतिर्सुरुचिरुत भुग्विभो रविर्विरोचनः सूर्या सविता रविलोचनः अनन्तो हुत भुग्भोक्ता सुखदो नैकजोग्रजा अनिर्वीण सदा मर्षि लोकाधिष्ठानमद्भुतः सनातनः तमः कपिलः कपिराप्ययः स्वस्तिदा स्वस्तिकृ स्वस्ति स्वस्ति भोक् स्वस्ति दाक्षिणा अरौद्रा कुण्डली चक्री विक्रम्युर्जितशासना शब्दातिगः शब्दसः शिशिर सर्वरीकरः आक्रुरापेशलो दक्षो दक्षिणाक्षमिणाम्बर विदत्तमो वीतभय पुण्यश्रवणकीर्तन उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनपर्यवसितः अनन्तरूपोऽनन्त श्रीर्जितमन्युर्भयापः चतुरस्त्रो गभीरात्मा विदिशो व्याधिशो दिशा अनादिर्भुर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमा आधारनिलयो धाता पुष्पहास प्रजागरः ऊर्ध्वगः सत्पथाचार प्राणद प्रणवपण प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्वस्तरोस्तार सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहन यज्ञभृद् यज्ञकृद् यज्ञी यज्ञभुवि यज्ञसाधना यज्ञान्तकृद् यज्ञगुह्य मन्नमन्नादये वचः आत्मयोनि स्वयं जातो वैखान सामगायनः देवकी नन्दनः स्रष्टा क्षितिश पापनाशनः शङ्खभृन्नन्दकी चक्री सार्ङ्गधन्वा गदाधर रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं यैदं शृणुयात् नित्यं यस्यापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमूत्रेह च मानव वेदान्तगो ब्राह्मणस्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धस्यात् क्षुद्रसुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामान्वाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान्य सदोत्थाय शुचिस्तद्गतमानसा सहस्रं वासुदेवस्य नाम्नामेतद् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः न भयं क्वचिदाप्नोति वीर्यं तेजस्स विन्दति भवत्यरोगो दुतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धमुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्नापदः दुर्गाण्यतितरत्यासु पुरुषः पुरुषोत्तमं तुभन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेवभक्तानामशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तवमधीयाना श्रद्धा भक्ति समन्वितः युज्येतात्मसुखं शान्ति श्रीधृति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामति भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौसचन्द्रार्कनक्षत्राखं दिशो भूर्महोदधि वासुदेवस्य वीर्येण विधृतानि महात्मनः
ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगति वसे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्तं तेजो बलं धृति वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचार प्रथमं परिकल्पते आचारः प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्मसः वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगाव्ययः इमं स्तमं भगवतो विष्णुर्व्यासेन कीर्तितम् पठेद्यैक्षते पुरुषः श्रेयप्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम्। ओम तत्सदिति श्रीमहाभारते शतशास्त्रायां संहितायां वैयासिक्यामानुशासनिके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णुर्दिव्यसहस्रनामस्तोत्रम्। हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत्। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता श्रीविष्णुसहस्रनामसहिता अथ करन्यासः। ओम अस्य श्रीमद्भगवद्गीता माला मंत्रस्य भगवान् वेदव्यास ऋषिः अनुष्टुप् छन्दः श्रीकृष्णः परमात्मा देवता सच्चानन्दसोऽसस्तं प्रज्ञावादः स्वास्येति बीजं सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज इति शक्तिः अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि माश्च इति कीलकं नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावक इत्यङ्गुष्ठाभ्यां नमः न चैनं क्लेदयन्त्यापो न शोषयति मारुत इति तर्जनीभ्यां नमः अच्छेद्योऽयमदाह्योऽयमक्लेद्यो स्वस्यैव च इति मध्यमाभ्यां नमः नित्यसर्वगतस्थाणुरसलोऽयं सनातन इति एत्यनामिकाभ्यां नमः पश्चिमे पार्थरूपाणि शतशोथसहस्रश इति कनिष्ठिकाभ्यां नमः नानाविधानि दिव्यानि नानावर्णकृतानि च इति करतलकरपृष्ठाभ्यां नमः इति करन्यासः। अथ हृदयादिन्यास नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावक इति हृदयाय नमः न सैनं क्लेदयन्त्यापो न शोषयति मारुत इति श्रीशे स्वाहा चेद्योऽयमतायोऽयमक्लेद्यो स्वस्यैव च इति शिखाय वसट नित्यसर्वगतस्थाणुरसलोऽयं सनातन इति कोशायम् पश्चिमे पार्थरूपाणि शतशोथसहस्रश इति नेत्रत्रयाय बहुषट् नानाविधानि दिव्यानि नानावर्णाकृतानि च इति अस्त्राय फट् श्रीकृष्णप्रीत्यर्थे पाठे विनियोगः। ओम पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन कृतां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब ददामि भगवद्गीते भवद्वेषिणीं। नमोऽस्तुते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्रा येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्न पारिजाताय तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। भीष्मद्रोणतथा जयद्रथचला गान्धारनीलोत्पला शल्यग्रावती कृपेणवाणी कर्णेन बेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावतीर्णस्वर्तिनी सुत्तीर्णा खलु पाण्डवैरणनदी कैवरतका केशव पाराशर्यवचा सरोजमबलं गीताथगन्धोत्कटं नानाख्यानककेसरमरिकथा सम्बोधनाबोधितं लोके सज्जन षट्पदैरहरः पेपीयमानमुदा भूयात् भारतपङ्कजं कलिमल प्रध्वंसिनः श्रेयसे मूकं करोति भासालं पङ्गुं लङ्घयते गिरिं यतिकृपातमहं वन्दे परमानन्दमाधवम्। अथ गीतामाहात्म्यं गीताशास्त्रमिदं पुण्यं य पठेत् प्रयतः पुमान् विष्णुः पदमवाप्नोति भयशोकादिवर्जितः गीताध्ययनशीलस्य प्राणायामपरस्य च
नैव सन्ति पापानि पूर्वजन्मकृतानि च मलनिर्मोचनं पुंसां जलस्नानं दिने दिने स्वकृतिगीतामसे स्नानं संसारमलनाशनं गीता सुगीता कर्तव्या किमन्ये शास्त्रविस्तरे या स्वयं पद्मनाभस्य मुखपद्माग्नि श्रिता भारतामृत सर्वस्वं विष्णुभक्ताग्नि श्रितम् गीता गङ्गोदकं पित्ता पुनर्जन्म न विद्यते सर्वोपनिषदो गावो दुग्धा गोपालनन्दना पार्थो वत्स सुधिर्भोक्ता दुग्धं गीतामृतं महत् एकं शास्त्रं देवकीपुत्र गीतामेको देवो देवकीपुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा अथ ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर् गायन्ति यं सामगः ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हरे कृष्ण। हजुरहरू सबैजना शुभ सन्ध्या। यो मेरो गार्गी चौलगा युट्युब च्यानलमा जोडिनु भएको छ, सब्सक्राइब गरिदिनु होला, कमेन्ट लेखिदिनु होला, सेयर गरिदिनु होला, लाइक गरिदिनु होला। सबैको रात्रि शुभ रहोस्, मङ्गल रहोस्। म आचार्य सुश्री गार्गी भारद्वाज बिदा हुन्छु। शुभ सन्ध्या।